शिवाय। चन्द्रमौलिं महादेवं त्रिनेत्रं करुणानिधिं भक्तानां मङ्गलं देवं वन्दे शम्भुमापतिम्। गङ्गाधरं शूलपाणिं नीलकण्ठं दयानिधिं भवभयहरं शान्तं चन्द्रमौलिं नमाम्यहम्। कैलासशिखरावासं नागहारं कृपाकरं भुक्तिमुक्तिप्रदातारं वन्दे देवाधिदैवतम्। शिवं शशिधरं देवं सर्वदुःखविनाशनम् आरोग्यं सौख्यमायुष्यं प्रयच्छ मे सदा शिव। भक्तवत्सल शम्भो त्वं चन्द्रशेखर शाश्वतं मम जीवनमङ्गल्यं कुरु देव नमोऽस्तु ते। ॐ चन्द्रमौलेश्वराय नमः। ॐ नमः शिवाय। चन्द्रमौलिं शिवं वन्दे शान्तरूपं कृपानिधिं भक्तहृत्पद्मनिलयं सर्वमङ्गलकारकम् शशिधरं उमाकान्तं गङ्गाधरमुमापतिं त्रैलोक्यनाथमीशानं वन्देऽहं चन्द्रशेखरम्। दुःखदारिद्र्यसंहर्तारं पापनाशनतत्परम् आरोग्यसौख्यदातारं नमामि शिवमव्ययम्। सोमवारप्रियं देवं भक्ताभीष्टप्रदायकम् मम चित्ते सदा तिष्ठ चन्द्रमौले महेश्वर। ॐ चन्द्रमौलेश्वराय नमः। ॐ नमः शिवाय। अनादिनिधनं देवं वेदवेदान्तवेदितं योगिध्येयपदाम्भोजं वन्दे चन्द्रमौलेश्वरम्। पञ्चवक्त्रं महातेजः दशदिक्प्रकाशकम् भक्ताभीष्टप्रदातारं शरण्यं शङ्करं भजे। नागयज्ञोपवीतं तं रत्नकुण्डलशोभितं करुणासिन्धुमीशानं नमामि शूलपाणिनं। कालकालं कृपालुं तं मृत्युञ्जयमनुत्तमम् स्मिताननं प्रसन्नाक्षं चन्द्रशेखरमाश्रये। गौरीहृदयसम्बद्धं भक्तहृत्कमलस्थितं नित्यं शिवमयं शान्तं वन्दे पार्वतीपुत्रम्।
यत्र यत्र शिवस्यैव नाम संकीर्त्यते मुहुः तत्र तत्र स्वयं शम्भु आनन्दं वितनोति हि धर्मार्थकाममोक्षाणां दातारं विश्वनाथकं ममाभीष्टं सदा पूर्णं कुरु देवदयानिधे चन्द्रमौलिशिवस्तोत्रं यः पठेत् भक्तिभावतः तस्य गृहे सदा लक्ष्मी शान्ति सौख्यं च वर्धते इति भक्त्या कृतं स्तोत्रं शिवपादार्चनाय वै स्वीकरोतु महादेवः कृपां कुर्यात् सदा शिवः हर हर महादेव ॐ नमः शिवाय चन्द्रबिम्बलसल्लाटं भक्तचेतः प्रकाशकम् पापनाशकरं देवं वन्दे चन्द्रमौळीश्वरम् शिवशक्तिसमायुक्तं सृष्टिस्थित्यन्तकारकं करुणार्द्रं जगन्नाथं नमामि परमेश्वरम् दीनबन्धुं दयासारं कृपासिन्धुं महेश्वरम् अनाथनाथमव्यग्रं शरणं ते सदा शिव त्रिपुरारिं महावीर्यं कामदर्पविनाशनम् चन्द्रमौलिं महादेवं त्रिनेत्रं करुणानिधिं भक्तानां मङ्गलं देवं वन्दे शम्भुमापतिम् गङ्गाधरं शूलपाणिं नीलकण्ठं दयानिधिं भवभयहरं शान्तं चन्द्रमौलिं नमाम्यहम् कैलासशिखरावासं नागहारं कृपाकरं भुक्तिमुक्तिप्रदातारं वन्दे देवाधिदैवतम् शिवं शशिधरं देवं सर्वदुःखविनाशनम् आरोग्यं सौख्यमायुष्यं प्रयच्छ मे सदा शिव भक्तवत्सल शम्भो त्वं चन्द्रशेखर शाश्वतं मम जीवनमङ्गल्यं कुरु देव नमोऽस्तु ते ॐ चन्द्रमौळीश्वराय नमः ॐ नमः शिवाय चन्द्रमौलिं शिवं वन्दे शान्तरूपं कृपानिधिं भक्तहृत्पद्मनिलयं सर्वमङ्गलकारकम् शशिधरम् उमाकान्तं गङ्गाधरमुमापतिं त्रैलोक्यनाथमीशानं वन्देऽहं चन्द्रशेखरम् दुःखदारिद्र्यसंहर्तारं
पापनाशन तत्परम् आरोग्यसौख्यदातारं नमामि शिवमव्ययम् सोमवारप्रियं देवं भक्ताभीष्टप्रदायकम् मम चित्ते सदा तिष्ठ चन्द्रमौले महेश्वर ॐ चन्द्रमौलेश्वराय नमः ॐ नमः शिवाय अनादिनिधनं देवं वेदवेदान्तवेदितं योगिध्येयपदाम्भोजं वन्दे चन्द्रमौलेश्वरम् पञ्चवक्त्रं महातेजः दशदिक्प्रकाशकम् भक्ताभीष्टप्रदातारं शरण्यं शङ्करं भजे नागयज्ञोपवीतं तं रत्नकुण्डलशोभितं करुणासिन्धुमीशानं नमामि शूलपाणिनम् कालकालं कृपालुं तं मृत्युञ्जयमनुत्तमम् स्मिताननं प्रसन्नाक्षं चन्द्रशेखरमाश्रये गौरीहृदयसम्बद्धं भक्तहृत्कमलस्थितं नित्यं शिवमयं शान्तं वन्दे पार्वतीप्रियं हरम् यत्र यत्र शिवस्यैव नाम संकीर्त्यते मुहुः तत्र तत्र स्वयं शम्भु आनन्दं वितनोति हि धर्मार्थकाममोक्षाणां दातारं विश्वनाथकं ममाभीष्टं सदा पूर्णं कुरु देवदयानिधे चन्द्रमौलिशिवस्तोत्रं यः पठेत् भक्तिभावतः तस्य गृहे सदा लक्ष्मी शान्ति सौख्यं च वर्धते इति भक्त्या कृतं स्तोत्रं शिवपादार्चनाय वै स्वीकरोतु महादेवः कृपां कुर्यात् सदा शिवः हर हर महादेव ॐ नमः शिवाय चन्द्रबिम्बलसल्लाटं भक्तचेतः प्रकाशकं पापनाशकरं देवं वन्दे चन्द्रमौलेश्वरम् शिवशक्तिसमायुक्तं सृष्टिस्थित्यन्तकारकं करुणार्द्रं जगन्नाथं नमामि परमेश्वरम् दीनबन्धुं दयासारं कृपासिन्धुं महेश्वरम् अनाथनाथमव्यग्रं शरणं ते सदा शिव त्रिपुरारिं महावीर्यं कामदर्पविनाशनम् चन्द्रमौलिं महादेवं त्रिनेत्रं करुणानिधिं
शशिधरं शूलपाणिं नीलकण्ठं दयानिधिं भवभयहरं शान्तं चन्द्रमौलिं नमाम्यहम् कैलासशिखरावासं नागहारं कृपाकरं भुक्तिमुक्तिप्रदातारं वन्दे देवाधिदैवतम् शिवं शशिधरं देवं सर्वदुःखविनाशनम् आरोग्यं सौख्यमायुष्यं प्रयच्छ मे सदा शिव भक्तवत्सल शम्भो त्वं चन्द्रशेखर शाश्वतं मम जीवनमङ्गल्यं कुरु देव नमोऽस्तु ते ॐ चन्द्रमौलेश्वराय नमः ॐ नमः शिवाय चन्द्रमौलिं शिवं वन्दे शान्तरूपं कृपानिधिं भक्तहृत्पद्मनिलयं सर्वमङ्गलकारकम् शशिधरं उमाकान्तं गङ्गाधरमुमापतिं त्रैलोक्यनाथमीशानं वन्देऽहं चन्द्रशेखरम् दुःखदारिद्र्यसंहर्तारं पापनाशनतत्परम् आरोग्यसौख्यदातारं नमामि शिवमव्ययम् सोमवारप्रियं देवं भक्ताभीष्टप्रदायकम् मम चित्ते सदा तिष्ठ चन्द्रमौले महेश्वर ॐ चन्द्रमौलेश्वराय नमः ॐ नमः शिवाय अनादिनिधनं देवं वेदवेदान्तवेदितं योगिध्येयपदाम्भोजं वन्दे चन्द्रमौलेश्वरम् पञ्चवक्त्रं महातेजः दशदिक्प्रकाशकम् भक्ताभीष्टप्रदातारं शरण्यं शङ्करं भजे नागयज्ञोपवीतं तं रत्नकुण्डलशोभितं करुणासिन्धुमीशानं नमामि शूलपाणिनं कालकालं कृपालुं तं मृत्युञ्जयमनुत्तमम् स्मिताननं प्रसन्नाक्षं चन्द्रशेखरमाश्रये गौरीहृदयसम्बद्धं भक्तहृत्कमलस्थितं नित्यं शिवमयं शान्तं वन्दे पार्वतीप्रियं हरम् यत्र यत्र शिवस्यैव नाम संकीर्त्यते मुहुः तत्र तत्र स्वयं शम्भु आनन्दं वितनोति धर्मार्थकाममोक्षाणां दातारं विश्वनाथकं ममाभीष्टं सदा पूर्णं कुरु
गुरुदेव दयानिधे। चन्द्रमौळि शिवस्तोत्रं यः पठेत् भक्तिभावतः तस्य गृहे सदा लक्ष्मी शान्ति सौख्यं च वर्धते। इति भक्त्या कृतं स्तोत्रं शिवपादार्चनाय वै। स्वीकरोतु महादेवः कृपां कुर्यात् सदा शिवः। हर हर महादेव। ॐ नमः शिवाय। चन्द्रबिम्बलसल्लाटं भक्तचेतः प्रकाशकम् पापनाशकरं देवं वन्दे चन्द्रमौळीश्वरम्। शिवशक्तिसमायुक्तं सृष्टिस्थित्यन्तकारकं करुणार्द्रं जगन्नाथं नमामि परमेश्वरम्। दीनबन्धुं दयासारं कृपासिन्धुं महेश्वरम् अनाथनाथमव्यग्रं शरणं ते सदा शिव। त्रिपुरारिं महावीर्यं कामदर्पविनाशनम्। चन्द्रमौळिं महादेवं त्रिनेत्रं करुणानिधिं भक्तानां मङ्गलं देवं वन्दे शम्भुमापतिम्। गङ्गाधरं शूलपाणिं नीलकण्ठं दयानिधिं भवभयहरं शान्तं चन्द्रमौळिं नमाम्यहम्। कैलासशिखरावासं नागहारं कृपाकरं भुक्तिमुक्तिप्रदातारं वन्दे देवाधिदैवतम्। शिवं शशिधरं देवं सर्वदुःखविनाशनम् आरोग्यं सौख्यमायुष्यं प्रयच्छ मे सदा शिव। भक्तवत्सल शम्भो त्वं चन्द्रशेखर शाश्वतं मम जीवनमङ्गल्यं गुरुदेव नमोऽस्तु ते। ॐ चन्द्रमौळीश्वराय नमः। ॐ नमः शिवाय। चन्द्रमौळिं शिवं वन्दे शान्तरूपं कृपानिधिं भक्तहृत्पद्मनिलयं सर्वमङ्गलकारकम् शशिधरम् उमाकान्तं गङ्गाधरमुमापतिं त्रैलोक्यनाथमीशानं वन्देऽहं चन्द्रशेखरम्। दुःखदारिद्र्यसंहर्तारं पापनाशन तत्परम् आरोग्यसौख्यदातारं नमामि शिवमव्ययम्। सोमवारप्रियं देवं भक्ताभीष्टप्रदायकम् मम चित्ते सदा तिष्ठ चन्द्रमौळे महेश्वर।
ॐ चन्द्रमौलेश्वराय नमः। ॐ नमः शिवाय। अनादिनिधनं देवं वेदवेदान्तवेदितं योगिध्येयपदाम्भोजं वन्दे चन्द्रमौलेश्वरम्। पञ्चवक्त्रं महातेजः दशदिक्प्रकाशकम् भक्ताभीष्टप्रदातारं शरण्यं शङ्करं भजे। नागयज्ञोपवीतं तं रत्नकुण्डलशोभितं करुणासिन्धुमीशानं नमामि शूलपाणिनम्। कालकालं कृपालुं तं मृत्युञ्जयमनुत्तमम्। स्मिताननं प्रसन्नाक्षं चन्द्रशेखरमाश्रये। गौरीहृदयसम्बद्धं भक्तहृत्कमलस्थितं नित्यं शिवमयं शान्तं वन्दे पार्वतीप्रियं हरम्। यत्र यत्र शिवस्यैव नाम संकीर्त्यते मुहुः तत्र तत्र स्वयं शम्भु आनन्दं वितनोति हि। धर्मार्थकाममोक्षाणां दातारं विश्वनाथकं ममाभीष्टं सदा पूर्णं कुरु देवदयानिधे। चन्द्रमौलिशिवस्तोत्रं यः पठेत् भक्तिभावतः तस्य गृहे सदा लक्ष्मी शान्ति सौख्यं च वर्धते। इति भक्त्या कृतं स्तोत्रं शिवपादार्चनाय वै। स्वीकरोतु महादेवः कृपां कुर्यात् सदा शिवः। हर हर महादेव। ॐ नमः शिवाय। चन्द्रबिम्बलसल्लाटं भक्तचेतः प्रकाशकम् पापनाशकरं देवं वन्दे चन्द्रमौलेश्वरम्। शिवशक्तिसमायुक्तं सृष्टिस्थित्यन्तकारकं करुणार्द्रं जगन्नाथं नमामि परमेश्वरम्। दीनबन्धुं दयासारं कृपासिन्धुं